ईपीजी पाठशालायां भवतां स्वागतम्। अहं शीतलाप्रसाद शुक्लः, पुराणे इतिहास विभागे सहाचार्यः। अद्य वयम् आधुनिक भारतम् इति विषये अध्ययनं करिष्यामः। आंग्ल शासनात् पूर्वं यूरोप जातीयानाम् आगमनं, फ्रांस आंग्लानां संघर्षः, भारते कंपनी राज्यस्य स्थापना, आंग्ल साम्राज्यस्य विस्तारः, जनविद्रोहः, भारतस्य प्रथम स्वतन्त्रता संग्रामः, भारते कंपनी शासनम्, क्रांतेः पश्चात् नवीन व्यवस्था, आंग्ल साम्राज्यस्य सीमांत नीतिः, औपनिवेशिक शासनान्तर्गतं भारतं, सामाजिक सुधारः, स्वतंत्रता आंदोलनं, भारतीय राष्ट्रीय कांग्रेसस्य स्थापना, बंग विभाजनं, क्रांतिकारिणः, गदर दलश्च, गांधिनः उदयः, संवैधानिक सुधारः, असहयोग आंदोलनं, सांप्रदायिकता, क्रांतिकारिणः, सविनय अवज्ञा आंदोलनं, कुरुत वामरत, स्वतंत्र भारत सैन्यं, देश विभाजनं, स्वतंत्रता प्राप्तिश्च, स्वतंत्रोत्तर भारतम्, उपलब्धयः, समस्याश्च। एते विषयाः अस्मिन् पाठे प्रस्तोष्यन्ते। आधुनिक भारतस्य इतिहास विमर्शे मुख्यतः तिस्रः दृष्टयः प्रयुज्यन्ते। साम्राज्यवादिनी दृष्टि, राष्ट्रवादिनी दृष्टि, मार्क्सवादिनी दृष्टि। साम्राज्यवादिनी दृष्ट्यां जातिधर्मः संप्रदायादि विभेदैः त्रस्तं रूढ़िवादी प्रगतिप्रकाशा अन्यभिज्ञं मध्यकालीन मूल्यसंयुक्तं भारतं यूरोपीय जातिभिः विशेषतः आंग्ल शासकैः उद्धारितम् उपकृतञ्च। राष्ट्रवादीनां विचारे आंग्लैः देशस्य स्वाभाविकः विकासः निरुद्धः, तेषां कुप्रयासैरेव देशस्य आधुनिककाले प्रवेशः चिरेण अभवत्। भारते आधुनिक विकासस्य मूलभूताः क्षमता दशाश्च अवर्तन्त। मार्क्सवादिनः सामाजिक आर्थिक प्रक्रियाया अध्ययनं कुर्वन्ति। वस्तुतः इतिहास विमर्शे संतुलित दृष्टिकोणस्य आवश्यकता विद्यते। प्रथमद्वये अतिवादिन्ये, तृतीयायां बाह्य प्रभावस्य अध्ययनमपि करणीयम्। आंग्ल आगमनात् पूर्वं भारतं उत्तर-सप्तदशशत ईस्वी वर्षे औरंगजेब इति मुगलशासकस्य मृत्योः पश्चात् भारते केन्द्रीय शासनं पूर्णतया विघटितम्। दिल्लीस्थ मुगलशासनं योग्योत्तराधिकारिणाभावे शनैः संकुचितं। दिल्ली अपि स्वार्थाधारित प्रमुखानां कुचक्राणामेव राजधानी अभवत्। तस्य शासकाः काष्ठपुत्तलिका एव अन्येषां हस्तेषु अनृत्यन्। प्रान्तीय शासकाः स्वतन्त्राः अभवन्। पश्चिम भारते मराठाशक्तिः प्रमुखा अविद्यत, परन्तु तस्याः प्रमुखेषु मतभेदाः वैमनस्य च अविद्येताम्। दक्षिणे निजाम, कर्णाटक, मैसूर राज्यानि प्रमुखानि आसन्। बंगप्रदेशे अलीवर्दी खां इत्यस्य सशक्त शासनम् अवर्तत, परन्तु तत्पश्चात् प्रदेशोऽयं पारिवारिक कुचक्रेषु निमग्नः। उत्तरभारते सिक्खानां स्वतन्त्रं सशक्त राज्यमासीत्। रणजीत सिंहः तेषां प्रख्यातशासको अवर्तत। ततः राज्यमिदम् अराजकमिवाभूत्। मध्यप्रदेशे हिन्दूनां, मुस्लिं शासकानाञ्च अनेकानि लघुराज्यानि आसन्, येषु परस्परं विद्वेषः, कटुता, शत्रुत्वञ्चासन्। तेषां शासकाः स्वराज्यमेव राष्ट्रं मन्यत, भोगविलासेषु निमग्नाश्च अवर्तन्त। शासकेषु दूरदृष्टेः अभावः आसीत्। सामाजिक दशापि शोचनीया अवर्तत। जातिभिः जातयः, वर्गैः वर्गाः, सम्प्रदायैः सम्प्रदायाः शोषिता। यद्यपि
शिल्प व्यापार दृष्ट्या स्थितिः उन्नता। ढाका लौपुर केन्द्राणि अदृश्यन्ते। ढाका नगरस्य तथैव काश्मीरस्य वाराणस्या च वस्त्रनिर्माणं सुप्रसिद्धम्। अत्रतः निर्यातितवस्तूनां विदेशेषु महतीयः अवर्तत। अतएव व्यापारिणां रूपेण वैदेशिकाः अत्र आयान्ति स्म। राजसत्तायां क्षीणायां सति व्यापारिणां प्रभावः अवर्धत। अपरे समुद्रतटवर्तीनां राज्ञां क्षेत्रेषु शान्तिकालः एव अवर्तत। देशस्य व्यापारिक विकासे एतद् द्वयमेव कारणं दृश्यते। यूरोपीय जातीयानाम् आगमनं 53 उत्तर 1400 ईस्वी तमे वर्षे कुस्तुतूनिया मार्गस्य तुर्कानां हस्तङ्गते जलमार्गम् अन्विष्य वास्को डी गामा नाम पुर्तगाल व्यापारी प्रथमतः कालीकटे सम्प्राप्तः। एवमेव पुर्तगाल व्यापारिणः प्रथमतः भारतम् आगतवन्तः। वास्को डी गामा, क्रेबल, अल्मीडा, एल्बुर्क आदयः पुर्तगाल व्यापारिणः राज्यपालाश्च भारतस्य सीमातटमाक्रान्तवन्तः। सिंहलद्वीपम् अधिकृतवन्तः, परन्तु तेषां धर्मप्रचारनीत्या दोषपूर्णशासनेन भ्रष्टाचारेण मुगलमराठाविरोधेन तेषां साम्राज्यनीतिः विफला। यद्यपि गोवादमनदीवद्वीपेषु 61 उत्तर 19 ईस्वी पर्यन्तं तेषां शासनम् अतिष्ठत्। तदनु डचजनाः भारतं प्राविशन् प्रारम्भे तु ते पुर्तगाल व्यापारिभिः संघर्षे विजिताः, परन्तु 17 शताब्द्याम् आङ्ग्लैः सह संघर्षे ते पराजितवन्तः। डच जनानां सर्वकारी उपक्रमः स्वार्थी कर्मचारिभिः यूरोपे पराजयात् आङ्ग्लशक्त्या प्रबलतया च असफलः सञ्जातः। 64 उत्तर 1600 ईस्वी वर्षे फ्रेंच ईस्ट इंडिया कंपनी स्थापिता। सूरत, मुसलीपट्टनम, पुदुचेरी, चंद्रनगरेषु सा स्वस्थानम् अकरोत्। 240 उत्तर 1700 ईस्वी पर्यन्तं सा केवलं व्यापारोन्नतये प्रायतत। तस्मिन् वर्षे डुप्ले इत्यस्य नेतृत्वे सा राजनीतौ हस्तक्षेपं प्रारब्धवती। 1600 वर्षे ईस्ट इंडिया कंपनी उपक्रमः स्थापितः। टॉमस रो इति राजदूतेन जहांगीर सभातः व्यापाराय विशेषानुमतिः प्राप्ता। औरंगजेब इति मुगलशासकस्य कालपर्यन्तम् उपक्रमस्य गतिविधयः नियन्त्रिताः। एकदा तेन उपक्रमस्य सर्वा सम्पत्तिरपि अधिकृता। तत्पश्चात् अयं निजी उपक्रमः राजनीतिं प्रत्युन्मुखो अभवत्। फ्रांस आङ्ग्लानां संघर्षः। पुर्तगाल डच उपक्रमयोः शक्तिः शीघ्रमेव क्षीणा, परन्तु द्वयोः अन्योर्मध्ये संघर्षः जातः। कर्णाटकस्य प्रथमयुद्धे फ्रांसोपक्रमः विजितः, परं यूरोपीय सर्वकारादेशेन सन्धिः जाता। तदनु हैदराबाद कर्णाटकयोः उत्तराधिकारप्रसङ्गेन द्वयोः संघर्षः प्रारब्धः। हैदराबादे डुप्ले समर्थितः मुजफ्फर जङ्गः, कर्णाटके चादासाहवः च प्रारम्भे जयम् आप्तवन्तौ, परन्तु कालान्तरे आङ्ग्लोपक्रमः विजितः। फ्रांस हस्ते जिंजी पदुचेरी मात्रम् अवशिष्टम्। आङ्ग्लसमर्थितः मुहम्मद अली कर्णाटकाधीशो घोषितः। डुप्ले प्रत्यावर्तितः। तृतीये कर्णाटकयुद्धे फ्रांस सेनापतिः काउंट लैली पराजितः। आयरकूटस्य नेतृत्वे वाडी वासस्थाने तस्य सेनापति बुशी निगृहीतः। एवमेव फ्रांसोपक्रमः स्वसर्वकारस्य आर्थिक-सैनिक-कारणेभ्यः कर्मचारिणाम् अयोग्यतया भ्रष्टाचारेण च भारतीयराजनीत्या निष्कासितः।
दक्षिण भारते आंग्लोपक्रमः सशक्त शक्तिरूपेण स्थापितः। भारते कंपनी राज्यस्य स्थापना कर्णाटकनीत्या उत्साहिताः आङ्ग्लाः बङ्गोपरि दृष्टिपातम् अकुर्वन्। तत्काले अनुभवहीनः सिराजुद्दौला तस्य शासकः आसीत्। आङ्ग्लानां दुर्गनिर्माणेभ्यः विक्षुब्धः सा तेषां दुर्गाणि अध्यकरोत्। किञ्चित् कालानन्तरम् आङ्ग्लसेनापतिः राबर्ट् क्लाइवः कोलकाताचन्द्रनगरयोः अधिकारम् अकरोत्। ततः षड्यन्त्रेण अमीचन्द्रं जगतश्रेष्ठिनं वङ्गसेनापतिं मीर्जाफर् इत्याख्यं स्वपक्षे सम्मेल्य प्लासीयुद्धे आङ्ग्लसेनापतिना वङ्गशासकं विजित्य वङ्गदेशो स्वप्रभावे कृतः मीर्जाफरः काष्ठपुत्तलिकाशासकः घोषितः। ततः वङ्गदेशकुशासनात् सोऽपि पदच्युतः। तस्य जामाता मीर् कासिमः शासकः घोषितः। मीर् कासिमः अवधनरेशस्य शुजाउद्दौला इत्याख्यस्य मुगलशासकस्य शाह आलम इति नाम्नः संगठनं कृत्वा बक्सरस्थाने आङ्ग्लसामुख्यम् अकरोत्। क्लाइवेन 64 ईस्वी वर्षे तं विजित्य आङ्ग्लशासनं स्थापितं। योग्यसेनापतिः कुटिलराजनीतिज्ञः धूर्तः चतुरः दृढप्रतिज्ञः दूरदर्शी क्लाइव इत्याख्यः भारते आङ्ग्लशासनस्य संस्थापकः कथ्यते। परन्तु तेन स्थापित द्विविध शासनस्य अक्षमतयैव वङ्गदेशः 70-उत्तर-1700 वर्षे भीषणदुर्भिक्षेण पीडितः। भारतीयोद्योगाश्च विनाशितः। वङ्गदुर्भिक्षे लक्षशः जनाः मृताः, कोटिशः पशवश्च नष्टाः। 270-उत्तर-1700 वर्षे आगतः राज्यपालः वारेन् हेस्टिङ्ग्स् द्वैधशासनं समाप्य व्यापारिकसुधारान् कृत्वा प्रवेशकरान् न्यूनीकृत्य व्यक्तिगतव्यापारं समाप्य भूसुधारान् विधाय न्यायालयानां पुनर्गठनं कृत्वा महत्कार्याणि अकरोत्। तस्य काले यो नियमनविधानम् उपक्रमेण कृतं तस्य काले रुहेलायुद्धः विजितः। वाराणसीनरेशः चेतसिंहः अन्यायेन जितः। धनप्राप्त्यै अवधशासकस्य स्त्रियः पीडिताः। अन्ततः सः आङ्ग्लदेशं प्रत्यावृतः। आङ्ग्लसाम्राज्यस्य विस्तारः। उत्तरभारते दृढीभूय आङ्ग्लाः दक्षिणं प्रति दृष्टिं दत्तवन्तः। यत्र हैदर् अली मैसूरुराज्यम् अधिकृत्य स्थितः आसीत् सा वेदनूर्, कालीकट्, कोचीन्, पालघाटम् अजयत्। तस्य उत्कर्षेण शङ्किता मराठाशक्ति तमाक्रम्य 4 जितवती। तया सह सा सन्धिमकरोत्। प्रथममैसूरुयुद्धे हैदर् अली निजाम संगठनम् आङ्ग्लैः विजितं। परं सपदि सा बम्बई सैन्यं विजित्य मद्रासनगरम् आक्रमत्। त्रस्ताः आङ्ग्लाः अन्ततः सन्धिं कृतवन्तः। युद्धमध्ये एव हैदर् अली मृतः। तस्य पुत्रः टीपू शेषयुद्धं सञ्चालितवान्। हैदर् अली कूटनीतिज्ञः, परिश्रमी, गुणग्राही, न्यायप्रियः, उदारहृदयश्च आसीत्। तृतीये मैसूरुयुद्धे मराठा निजाम समर्थितः आङ्ग्लः वीरतया युध्यमानं टीपूनरेशं जित्वा सन्धिम् अकरोत्। चतुर्थयुद्धे मराठा निजाम आङ्ग्लानां संगठनेन टीपू पराजितः, निहतश्च। सः महत्वाकांक्षी वीरः, सैन्यकुशलश्च आसीत्। सः स्वसैन्यस्य आधुनिकीकरणाय सदैव प्रायतत। परन्तु संगठनस्य समक्षे तस्य कौशलं विफलं। पेशवा नारायणरावस्य उत्तराधिकारप्रसङ्गे षड्यन्त्रकारिणः तस्य भ्रातुः रघुरावस्य सहायतां कृत्वा आङ्ग्लैः प्रथममराठायुद्धः प्रारब्धः, यस्मिन् ते पराजिताः, अपमानपूर्वकं सन्धये विवशीकृताः। तदनन्तरे
सहायक संधिं नीत्वा वैलेजली राज्यपालरूपेण 98 उत्तर 1700 ईस्वी वर्षे आगतः। सहायक संधिना देशीय राज्यानि पंगवः अभवन्। वैलेजली आली जाह विद्रोहे सहायतां कृत्वा निजाम राज्ये सहायक संधिम् आरोपितवान् ततः मैसूर राज्यम् अध्यकरोत्। अनन्तरे सा टीपू सहायतारोपे कर्णाटक राज्यस्य शासनम् अधिगतवान्। तंजौर सूरतम् अधिकृतवान्। ततः सा मराठा राज्ये ध्यानम् अयच्छत्। मराठा कूटनीतिज्ञः नाना फड्नवीसः 55 वर्षे यावत् संघनेतृत्वं कृत्वा मृत्युं प्राप्तवान्। तस्य पुत्रस्य बाजीरावस्य अन्य मराठा प्रमुखैः संघर्षो अभवत्। भयभीतः बाजीरावः आङ्ग्लानां शरणं गतः। तेन सह वेसिन संधिरभवत्। येन पेशवा आङ्ग्लमाश्रितः द्वितीय मराठा युद्धे भोंसले सिन्धिया प्रमुखयोः सैन्यं जित्वा द्वाभ्यां सह पृथक् पृथक् सन्धिः कृता। 1814 ईस्वी वर्षे आङ्ग्लैः अन्यः प्रमुखः जसवन्तसिंहः होल्करः विजितः। हेस्टिङ्ग्स् नेतृत्वे तृतीय मराठा युद्धे पेशवा आङ्ग्लैः पराजितः। अप्पा साहब भोसले घर्षितः। होल्करः जितः। सिन्धी यागायक वार्ड प्रमुखौ सन्धये बाधितौ। एवमेव एकत्वाभावे अयोग्यनृत्वे दुर्बलशासनत्वात् एकैकशः मराठा प्रमुखाः आङ्ग्लैः विजिताः। हेस्टिङ्ग्स् काले एव गोर्खा शक्तिः अमरसिंह थापा नेतृत्वे पराजिता। स पिण्डारी लुण्ठकानां समूहम् अदलयत् च। लॉर्ड मिण्टो 9 उत्तर 1800 ईस्वी वर्षे रणजीतसिंहेन पाञ्चालनृपेण सह सन्धिम् अकरोत्। येन तस्य राज्यस्य सीमा शतद्रुनदीपर्यन्तं सीमिता। ततः पूर्वम् आङ्ग्लराज्यं स्वीकृतं रणजीतसिंहः मुल्तान् कश्मीर पुरुषपुर पर्यन्तं स्वराज्यं विस्तारितवान्। सः उत्तमशासकः कुशलसैनिकः साहसी उदारः धार्मिकः संगठनकर्ता कूटनीतिज्ञश्च आसीत्। तत्पश्चात् सिक्खराज्ये उत्तराधिकार संघर्षः प्रारब्धः। अन्ततः 45 उत्तर 1810 ईस्वी वर्षे वजीरलाल सिंहस्य नेतृत्वे खालसा सैन्यं शतद्रुं पारं कृतवती। प्रथम सिख युद्धः प्रारब्धः। विश्वासघातीनां सहायतया आङ्ग्लाः जितवन्तः। अल्पवयस्कः दिलीप सिंहः राजा घोषितः। द्वितीय सिख युद्धे सिख सैन्यं विजित्य डलहौजी सर्वं राज्यम् अधिकृतवान्। दिलीप सिंहं इंग्लैंड देशं प्रेषितवान्। हेस्टिङ्ग्स् राज्यपालः कामरूप अधिकृतवान्। ततः जलमार्गेण प्रथम बर्मा युद्धे राजधानीं रंगून नगरम् अध्यकरोत्। बर्मा नरेशं विजित्य याण्डबू सन्धिम् अकरोत्। सन्धिम् अस्वीकृत्य नवीनोत्तराधिकारी थरावडी आङ्ग्लान् तिरस्कृतवान्। व्यापारिक कारणेभ्यः तथैव डलहौजी इत्यस्य साम्राज्यवादिनी नीत्या द्वितीय बर्मा युद्धः 52 उत्तर 1810 ईस्वी वर्षे आरभत। युद्धं जित्वा दक्षिण ब्रह्मदेशः आङ्ग्लसाम्राज्ये समामेलितः। ऋषीय देशस्य आक्रमणभयात् आङ्ग्लाः अफगानदेशे अधिकारः स्यादिति निश्चितवन्तः। अत एव 38 उत्तर 1810 ईस्वी वर्षे निर्वासित अफगान प्रमुख शाह सुजा रणजीत सिंह आङ्ग्लानां मध्ये त्रिदलीय संधि अभवत्। जान कीन इत्यस्य नेतृत्वे प्रथम अफगान युद्धः संजातः। अफगान सैन्यं पराजितम्। आङ्ग्लानां काष्ठपुत्तलिका शाह सुजा नृपो अभवत्। परन्तु शीघ्रमेव अकबर खां इत्यस्य नेतृत्वे अफगान विद्रोहो अभवत्। सहस्रशः आङ्ग्लाः मारिताः। तदनु आङ्ग्लसेना केवलं प्रतिशोधाय आक्रामत्। गजनी काबुलादि नगराणि विनाश्य भीषणहत्याकाण्डम् अरचयत्। मुक्तः प्रथम पराजित शासकः दोस्त मुहम्मदः पुनः
राजा अभवत्। एलिन् वराक् काले आङ्ग्लसैन्यं 43 उत्तर 18 ईस्वी वर्षे लज्जापूर्ण विधिना सिन्धम् अजयत्। अनेक लघुराज्यान्यपि आङ्ग्लैः अधिकृतानि। अन्तिमरूपेण लॉर्ड डलहौजी इत्यस्य काले राज्यापहरणनीत्या अनेकराज्यानां स्वतन्त्रता अपहृता। तेन नृपाणां दत्तकपुत्राधिकाराः निरस्ताः। एवमेव सतारा, नागपुर, झांसी, बरार, सिक्किम, अवधादिराज्यानि अधिकृतवान्। इयं नीतिः गर्हिता, निन्दनीया, अत्याचारिणी चासीत्, या प्रथमस्वतन्त्रतासङ्ग्रामस्य प्रमुखकारणम् अभवत्। जनविद्रोहः। आङ्ग्लशासकानां शोषणस्य विरोधे 57 उत्तर 18 वर्षतः पूर्वमेव नैके जनविद्रोहाः अभवन्। येषां नामानि दीयन्ते। फतेहशाही विद्रोहः, देवी सिन्हा विद्रोहः, बिशनपुर विद्रोहः, पल्लव्यकाराणां विद्रोहः, विजयीरामराजे विद्रोहः, पारचे राजे विद्रोहः, सन्यासी विद्रोहः, कोल विद्रोहः, भूमिज विद्रोहः, मोपला विद्रोहः, संथाल विद्रोहः, बाहवी विद्रोहः, फैराजी विद्रोहः। येषां विद्रोहाणां कारणानि आर्थिक शोषण नीतिः, सामाजिक दुर्गतिः, दुर्भिक्षा, राज्यस्य जनकल्याणकर्माणि प्रति उपेक्षाभावः इत्यादीनि आसन्। एतेषां प्रतिक्रियायामेव प्रथमस्वतन्त्रतासङ्घर्षः विवेचनीयः। भारतस्य प्रथमस्वतन्त्रतासङ्ग्रामः। 57 उत्तर 18 इत्यस्य महाविद्रोहः आङ्ग्ललेखकैः प्रायः सैनिकः विद्रोहः, राष्ट्रीयविद्रोहः वा कथितः, परन्तु नेहरू, सावरकर, अशोक मेहता, वृन्दावनलाल वर्म महोदयैः प्रमाणितम् अस्य प्रकृतिः राष्ट्रीया अवर्तत। इयं राष्ट्रीयक्रान्तिः आङ्ग्लानां विरुद्धे प्रथमस्वाधीनतासङ्घर्षः आसीत्। अस्य विद्रोहस्य अनेकानि कारणानि अमन्यन्त, येषु प्रमुखानि सन्ति राजनैतिककारणानि, आङ्ग्लानां कुत्सिता साम्राज्यवादिनी नीतिः, सहायकसन्धि कृता आर्थिकभारः, राज्यापहरणनीतिः, निवृत्तिराशि उपाधीनां समापनं, राज्येषु प्रतिबन्धाः, भूमिपानाम् अधिकारोपहरणम्, उच्चवर्गान् प्रति दुर्व्यवहारः इत्यादयः राजनैतिककारणानि अविद्यन्ते। धार्मिककारणानि: ईसाई धर्मप्रचारः, भारतीयधर्माणां तिरस्करणं, गोशूकरमेधोयुक्तकारतूष प्रयोगः ईदृशानि कारणानि अवर्तन्त। सामाजिककारणानि: आङ्ग्लशिक्षाप्रसारः, वैदेशिकवस्तूनां प्रयोगः, सतीप्रथा, बालविवाह आदि सामाजिकप्रथासु प्रतिबन्धः, पाश्चात्यसंस्कृतेः प्रसारः। सामाजिककारणानि: आर्थिककारणानि, भारतीयोद्योगानां विनाशः, कराणाम् आधिक्यं, भूमिकराणाम् अनुचितव्यवस्था, देशीयव्यापारप्रणाल्याः विनाशः, शिल्पानां हतोत्साहनं, भारतीय आत्मनिर्भरव्यवस्थायाः नाशः। आर्थिककारणानि अविद्यन्ते। सैन्यकारणानि: भारतीयसैनिकान् प्रति दुर्व्यवहारः, वेतनविभेदः, पदोन्नतौ भेदभावः, उच्चपदेषु आङ्ग्लानां नियुक्तिः, भारतीयान् प्रति अविश्वासः, देशीयनरेशानां विरोधः चेति सैन्यकारणानि। एवमेव पूर्वतः एव क्रान्तेः पृष्ठभूमिः रचिता। तात्कालिककारणानि केवलं वह्निं प्राज्वालयन्। साम्राज्यस्य शोषकनीतिकारणादेव 57 उत्तर 18 ईस्वी वर्षस्य पश्चादपि अनेक जनान्दोलनानि अभवन्। येषु मुख्यानि सन्ति: बङ्गस्य नीलविद्रोहः, मालावारे मोपला कृषक विद्रोहः, बङ्गस्य पावना कृषक विद्रोहः, रैयतवारी प्रथा कारणात् दक्षिणस्य विद्रोहः, आन्ध्रस्य कोयादिवासी विद्रोहः, विरसामुण्डा आदिवासी विद्रोहः। एतदतिरिच्य श्रमिकवर्गस्य अनेकान्दोलनानि चाभवन्। सामाजिक सुधारः: 29 उत्तर 18 ईस्वी
वर्षे राजा राममोहन रायेण ब्रह्मसमाजस्य स्थापना कृता। तदनु महाराष्ट्रे सत्यशोधकसमाजः, केरले नारायण धर्मपरिपालनसभा प्रार्थनासमाजः, परमहंसमण्डलः, आर्यसमाजः, रामकृष्णमिशनः, अहमदिया इत्यादयः स्थापिताः। आर्यसमाजादिसङ्घटना न केवलम् आन्तरिककुरीतीनां समापनाय प्रायतन्त अपितु वैचारिकस्तरे आङ्ग्लान् प्रतिरोधितवन्तः अपि। भारतीयराष्ट्रीयकाङ्ग्रेसस्य स्थापना 28 दिसम्बर् 85 उत्तर 18तमे वर्षे मुम्बईप्रदेशस्य गोकुलदास तेजपाल संस्कृत महाविद्यालये काङ्ग्रेसस्य उद्घाटनसत्रं विहितम्। अग्रे गत्वा अनेन राष्ट्रीयान्दोलने प्रमुखा भूमिका निर्वाहिता। विविधभाषाणां साहित्यैः, समाचारपत्रैः, पत्रिकाभिश्च एतत् कृते पृष्ठभूमिः पूर्वमेव रचिता। वन्दे मातरं गीतं बङ्किमचन्द्रेण 575 उत्तर 1800 ईस्वी वर्षे रचितं। भारतेन्दु हरिश्चन्द्र साहित्ये राष्ट्रीयान्दोलनस्य पूर्वरूपं दृश्यते। काङ्ग्रेस्तः पूर्वमपि अनेकाः संस्थाः राजनैतिकचेतनायै स्थापिताः। काङ्ग्रेस् दलस्य संस्थापकः ए.ओ. ह्यूम महोदयः आसीत्। बङ्गविभाजनं बङ्गप्रदेशे राष्ट्रवादीनां वर्धमानान् गतिविधीन् विलोक्य लॉर्ड कर्जन काले बङ्गप्रदेशः द्वयोः भागयोः विभक्तः, परन्तु तत्र चतुर्दिक्विरोधः अभवत्। भारतस्य अन्यक्षेत्रे समर्थिताः विरोधे तत्र क्रान्तिकारिणां क्रियाकलापम् आरब्धं। स्वदेशी आन्दोलनैः राष्ट्रवादीनां प्रभावः अवर्धत। अन्ततः 11 उत्तर 19 ईस्वी वर्षे बङ्गप्रदेशः पुनरेकीकृतः। अस्मिन् अनन्तरे प्रथमविश्वयुद्धः प्रारब्धः। प्रत्यक्षतः उदासीनमपि भारतं तेन प्रभावितं। ब्रिटिश सर्वकारस्य अस्मिन् प्रभूतधनं व्ययीभूतं। तस्य पूर्तये कराधिक्येन जनाः पीडिताः, मूल्येषु महार्घता वृद्धा, भारतीय उद्योगपतयः लाभान्वितः, त्रस्ता जनता जनान्दोलनाय सन्नद्धा। तत्काले विश्वस्य विभिन्नदेशेषु मार्क्सवादस्य प्रभावः अवर्तत। तस्य व्यावहारिकरूपं ऋषीय क्रान्तौ दृष्टं। 5 उत्तर 19 वर्षे घटितेयं क्रान्तिः जनान् प्रेरयत्। कारागारे क्षिप्तस्य तिलकस्य मुक्तये 12 उत्तर 19 वर्षे भारते श्रमिकाणां प्रथमो कार्यविघ्नः आयोजितः। जनसाधारणस्य आन्दोलने प्रतिभागितायाः आवश्यकता अनुभूता। भारते मार्क्सवादः आदर्शरूपेण दृष्टः। क्रान्तिकारिणः अनेन विशेषतया प्रभाविताः अदृश्यन्त। तत्कालीनसाहित्ये अपि मार्क्सवादस्य प्रभावः दृश्यते। भारतीयराजनीतौ गान्धिनः उदयः 2 अक्टूबर 69 उत्तर 1800 वर्षे लब्धजन्मा मोहनदास करमचन्द गान्धी अधिवक्तृशिक्षायै इंग्लैंड देशं गतवान्। तत्र तेन आङ्ग्लानां भेदभावनीतिरनुभूता। अधिवक्ता भूत्वा सा अधिवक्तृकार्याय एव दक्षिण अफ्रीका देशे गतः। ततः सः आङ्ग्लात्याचाराणां घृणितरूपं दृष्टवान्। तत्र दक्षिण अफ्रीका देशे गतः। ततः सः आङ्ग्लात्याचाराणां घृणितरूपं दृष्टवान्। तत्र विविधान्दोलनानि सञ्चाल्य सः 15 उत्तर 19 वर्षे भारतं प्रत्यावृतः। तदेव तेन साबरमतीतटे आश्रमः स्थापितः। स्वराजनीतिकगुरोः गोखले महोदयस्य अनुरोधेन वर्षपर्यन्तं सा राजनीतौ किमपि नोक्तवान्। 17 उत्तर 19 18 वर्षे तेन त्रयाणां स्थानीयजनान्दोलनानां नेतृत्वं कृतम्। एतान्यासन् कृषकसमस्याजन्य चम्पारण आन्दोलनं, कृषकसमस्याजन्य खेड़ा आन्दोलनं, श्रमिकाणाम् अहमदाबाद आन्दोलनं, धर्म प्रभावित गांधी विचारधारा या
मुख्यास्त्राणि आसन्। सत्याग्रह, अहिंसा, धर्म, स्वराज्यम, स्वदेशी। तेन सर्वजनेभ्यः स्वराज्य व्याख्या हिंद स्वराज पुस्तिकायां कृता। अहिंसात्मक विरोधाय जनाः प्रेरिताः। धर्मस्य समन्वयात्मकोज्ज्वल रूपं स्वीकृतं। जनकल्याणाय तथैव आर्थिक प्रतिरोधाय स्वदेशी आंदोलनं प्रचारितं। देश विभाजनं स्वतंत्रतां निश्चितां मत्वा आंग्ल शासनं मुस्लिम लीग संस्थां प्रोत्साहितवत्। 45-19 वर्षे ब्रिटेन संघे श्रमिकदलः विजितः। सः शीघ्रतया भारते सत्ताहस्तान्तरणाय कृतसङ्कल्पः अदृश्यते। 46-19 वर्षे संवैधानिक निर्वाचनानि अभवन्। कांग्रेसदलः अधिकांश प्रान्तेषु विजितवान्। मुस्लिम लीग संस्था मुस्लिम मतेषु अधिकांशान् गृहीतवती। कैबिनेट मिशन शांतिपूर्णरीत्या सत्ताहस्तान्तरणाय प्रायतत्। अधीरा विक्षुब्धा लीग संस्था स्थाने स्थाने जनसंघर्षम् आयोजितवती। बम्बई, पूर्वी बंगाल, बिहार, उत्तर प्रदेश, पांचाल, पश्चिम प्रान्तेषु हिंसकाः जनसंघर्षाः अभवन्। महिलानां बलात्कारः, सम्पत्तिनाशः, निर्ममहत्या, अमानवीय कृत्याः आरब्धा। अन्ततः 3 जून 1747 वर्षे विभाजन योजना निश्चिता। तदनुसारेण 15 अगस्तः 1747 वर्षे विभाजनम् अभवत्। भारतं पाकिस्तानं द्वौ देशौ निर्मितौ स्वतन्त्रता प्राप्तिः। लीग संस्थाया दुराग्रहेण आङ्ग्लानां कुनीत्या भारतीय दलानाम् अनेकेन कतिपय नेतॄणाम् अदूरदृष्टेः विभाजितं भारतं 1747 वर्षस्य अगस्त मासस्य 15 तिथौ स्वातन्त्र्यम् अलभत। ये आङ्ग्लाः 1749 पर्यन्तं भारतस्वतन्त्रतां प्रति उदासीनः आसन्। ते कथं 4 वर्षेषु यो तत्परः अभवन्। अस्य कारणानि गणयन्ते। जनान्दोलनानि, सैन्यविद्रोहः, ब्रिटिश देशे सर्वकारपरिवर्तनं, साम्प्रदायिक अव्यवस्था, स्वतंत्र भारत सैन्यस्य संघर्षः, आङ्ग्लानां व्यापारिक हितानां विनाशः, स्वतंत्र भारतस्य उपलब्धिषु लोकतन्त्रस्य सशक्तीकरणं, संवैधानिक संस्थानां स्वतंत्रता, कृषि उत्पादने प्रायशः आत्मनिर्भरता, विज्ञानस्य प्रगतिः, साम्प्रदायिकतायाम् अंकुशः, व्यक्तिगत स्वतंत्रता, आर्थिकोन्नतिः, भूमिपानाम् उन्मूलनं, नगरीय समृद्धि, देशे यो विश्वस्तरीय सुविधानां प्राप्तिः, संचार साधनानां विकासः, परिवहन साधनानाम् अभूतपूर्व वृद्धि इत्यादयः गण्यन्ते। समस्या: देशः विश्वशक्तिरूपेण प्रतिष्ठापयितुम् अग्रसरः, परन्तु काश्चित् समस्याः तस्य गतिं मन्दं कुर्वन्ति। एतासु भ्रष्टाचारः, सामाजिक विषमता, नागरिक सहयोगाभावः, कृषे मन्दविकासः, देशे द्वैध विकासः, ग्राम नगराणाम् अन्तरं, जनसंख्या नियोजनम्, आतंकवादः, महार्घता, वर्गीय वैषम्यं, पर्यावरण विनाशः, उचित शिक्षायाः अभावः प्रमुखाः सन्ति। गायन्ति देवः किल गीतकानि, धन्यास्ते भारत भूमि भागे, स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। वीरवरेण्यानां भगत सिंह, चंद्रशेखर आजाद, राम प्रसाद बिस्मिल, वीर सावरकर, खुदीराम बोस, महर्षि दयानंद, स्वामी विवेकानंद, लोकमान्य बाल गंगाधर तिलक, लाला लाजपत राय, चित्तरंजन दास, गोपाल कृष्ण गोखले, महात्मा गांधी, सुभाष चंद्र बोस, जवाहरलाल नेहरू, सरदार वल्लभ भाई पटेल, श्यामा प्रसाद मुखर्जी प्रभृतियों मातृभूमि संरक्षणार्थं परतंत्रतापाश विच्छेदार्थं च स्वजीवनं बलिदान भावनया
समर्पितवन्तः ते गायन्ति वन्दे मातरं सुजलां सुफलां मलयज शीतलां। धन्यवादः।